श्रीमात्रे नमः। देवी नारायणीमु दशकं 7। कृष्णस्य तस्य अरणितः सुकाक्यः तव प्रसादादजनिष्ठपुत्रः हृष्टो मुनिर्मङ्गलकर्मचक्रे तत्रादितेया ववृषः सुमानि किञ्चिज्जगुः केचन वाद्यघोषं चक्रुश्चनाकेन नृतुस्त्रियश्च वायुर्ववौ स्पर्शशुकः सुगन्धः शुकोद्भवे सर्वजनः प्रवृष्टाः बालस्य सद्यो ववृधे सुचेता बृहस्पतेरात समस्तविद्यः दात्वा विनीतो गुरुदक्षिणाञ्च प्रत्यागतो हर्षयति स्म तातं युवानमेकान्ततपः प्रवृत्तं व्यासः कदाचित् सुखमेव मोचे वेदांशशास्त्राणि च वेत्सि पुत्रा कृत्वा विवाहं भव सद्गृहस्थः सर्वश्रमाणां कवयो विशिष्टा गृहश्रयं श्रेष्ठतरं वदन्ति तमाश्रितस्तिष्ठति लोक एषा यजस्वदेवान् विधिवत् पितृश्च तवास्तु सत्पुत्रऋणादहञ्च मुच्येयमां त्वां सुखिनं कुरुष्व पुत्रः सुखायात्र परत्र च स्यात् त्वां पुत्रतीव्रैरबलेतपोभिः किञ्चित् प्रमादीनि सदेन्द्रियाणि हरन्ति चित्तं प्रसभं नरस्य पश्यन् पिता मे जननीं तपस्वी पराशरोऽपि स्मरमोहितोऽभूत् य आश्रमादाश्रममेति तत्तत् कर्माणि कुर्वन् स सुखी सदा स्यात् गृहश्रमो नैव च बन्धहेतुः त्वया च धीमन् क्रियतां विवाहः एवं ब्रुवाणोऽपि शुकं विवाहादि असक्तम् आज्ञाय पितेव रागी पुराणकर्ता च जगद्गुरुः स मया निमग्नो आश्रुविलोचनोऽभूत् भोगेषु मे निःस्पृहतास्तु मातः प्रलोभितो मा करवाणि पापं मा बाधतां मां तव देवि माया मायाधिनाथे सततं नमस्ते अरण्ये रणे दारुणे शत्रुमध्ये अनले सागरे प्रान्तरे राजगेहे त्वमेका गतिर्ते विनिस्तरनौका नमस्ते जगत्कारिणि त्राहि दुर्गे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदि।